सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दहसितेक्षणां सशरचापपाशाङ्कुशाम् अशेषजनमोहिनीमरुणमाल्यभूषोज्ज्वलां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकाम्। अस्य श्रीललितात्रिशतिस्तोत्रमहामन्त्रस्य भगवान् हयग्रीवऋषिः, अनुष्टुप्छन्दः, श्रीललितामहेश्वरी देवता, ऐं बीजं, क्लीं शक्तिः, सौः कीलकं। मम चतुर्विधफलपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। औमित्यादिभिः अङ्गन्यासकरन्यासाः कार्याः। ध्यानम् अतिमधुरचापहस्ताम् अपरिमितामोदबाणसौभाग्याम् अरुणाम् अतिशयकरुणाम् अभिनवकुलसुन्दरीं वन्दे। अथ श्रीललितात्रिशतिस्तोत्रम्। श्रीहयग्रीव उवाच। ककाररूपा कल्याणी कल्याणगुणशालिनी कल्याणशैलनिलया कमनीया कलावती कमलाक्षी कल्मषघ्नी करुणामृतसागरा कदम्बकाननावासा कदम्बकुसुमप्रिया कन्दर्पविद्या कन्दर्पजनकापाङ्गवीक्षणा कर्पूरवीटिसौरभ्यकल्लोलितककुप्तटा कलिदोषहरा कञ्जलोचना कम्रविग्रहा कर्मादिसाक्षिणी कारयित्री कर्मफलप्रदा एकाररूपा चैकाक्षरेकानेकाक्षराकृतिः एतत्तदित्तनिर्देश्या चैकानन्दचिदाकृतिः एवमित्यागमाबोध्या चैकभक्तिमदर्चिता एकाग्रचित्तनिर्ध्याता चैषणारहिता धृता एला सुगन्धिचिकुरा चैनः कूटविनाशिनी एकभोगा चैकरसा चैकैश्वर्यप्रदायिनी एकातपत्रसाम्राज्यप्रदा चैकान्तपूजिता एधमानप्रभा चैजदने जगदीश्वरी एकवीरादिसंसेव्या चैकप्राभवशालिनी ईकाररूपा चेषित्री चेप्सितार्थप्रदायिनी ईदृगित्यविनिर्देश्या चेश्वरत्वविधायिनी ईशानादिब्रह्ममयी चेषित्वाध्यष्टसिद्धिदा ईक्षित्रीक्षणसृष्टाण्डकोटिरीश्वरवल्लभा ईडिता चेश्वरार्धाङ्गशरीरेशाधिदेवता ईश्वरप्रेरणकरी चेशताण्डवसाक्षिणी ईश्वरोत्सङ्गनिलया चेति बाधा विनाशिनी ईहा विरहिता चेशशक्तिरीषत्स्मितानना लकाररूपा ललिता लक्ष्मी वाणी निषेविता लाकिनी ललनारूपा लसद्दाडिमपाटला ललन्तिकालसत्फाला ललाटनयनार्चिता लक्षणोज्ज्वलदिव्याङ्गी लक्ष्यकोट्यण्डनायिका लक्ष्यार्था लक्षणागम्या लब्धकामालतातनुः ललामराजदळिका लम्बिमुक्तालताञ्चिता लम्बोदरप्रसूर्लभ्या लज्जाढ्यालयवर्जिता ह्रींकाररूपा ह्रींकारनिलया ह्रीं पदप्रिया ह्रींकारबीजा ह्रींकारमन्त्रा ह्रींकारलक्षणा ह्रींकारजपसुप्रीता ह्रीं मती ह्रीं विभूषणा ह्रीं शीला ह्रीं पदाराध्या ह्रीं गर्भा ह्रीं पदाभिधा। ह्रींकारवाच्या ह्रींकारपूज्या ह्रींकारपीठिका ह्रींकारवेद्या ह्रींकारचिन्त्या ह्रीं ह्रीं शरीरिणी हकाररूपा हलधृत्पूजिता हरिणेक्षणा हरप्रिया हराराध्या हरिब्रह्मेन्द्रवन्दिता हयारूढा सेविताङ्घ्रिर्हयमेधसमर्चिता हर्यक्षवाहना हंसवाहना हतदानवा हत्यादिपापशमनी हरिदश्वादिसेविता हस्तिकुम्भोत्तुङ्गकुचा हस्तिकृत्तिप्रियाङ्गना हरिद्राकुङ्कुमादिग्धा हर्यश्वाध्यमराचिता हरिकेशसखीहादिविद्या हालामदालसा सकाररूपा सर्वज्ञा सर्वेशी सर्वमङ्गला सर्वकर्त्री सर्वभर्त्री सर्वहन्त्री सनातनी सर्वानवध्या सर्वाङ्गसुन्दरी सर्वसाक्षिणी सर्वात्मिका सर्वसौख्यदात्री सर्वविमोहिनी सर्वाधारा सर्वगता सर्वावगुणवर्जिता सर्वारुणा सर्वमाता सर्वभूषणभूषिता ककारार्था कालहन्त्री कामेशी कामितार्थदा कामसञ्जीविनी कल्या कठिनस्तनमण्डला करभोरुः कलानाथमुखी कचजिताम्बुदा कटाक्षस्यन्दिकरुणा कपालिप्राणनायिका कारुण्यविग्रहा कान्ता कान्तिधूतजपावलिः कलालापा कम्बुकण्ठी करनिर्जितपल्लवा कल्पवल्ली समभुजा कस्तूरी तिलकाञ्चिता हकारार्था हंसगतिर्हाटकाभरणोज्ज्वला हाराहारिकुचा भोगा हाकिनी हल्यवर्जिता हरित्पतिसमाराध्या हठात्कारहतासुरा हर्षप्रदा हविर्भोक्त्री हार्दसन्तमसापहा हल्लीहालास्य सन्तुष्टा हंसमन्त्रार्थरूपिणी हानोपादाननिर्मुक्ता हर्षिणी हरिसोदरी हा हा हू हू मुखस्तुत्या हानिवृद्धिविवर्जिता हय्यङ्गवीनहृदया हरिकोपारुणांशुका लकारार्धा लता पूज्या लयस्थित्युद्भवेश्वरी लास्यदर्शनसन्तुष्टा लाभालाभविवर्जिता लङ्घेतराघ्या लावण्यशालिनी लघुसिद्धिदा लाक्षारससवर्णाभा लक्ष्मणाग्रजपूजिता लभ्येतरा लब्धभक्तिसुलभा लाङ्गलायुधा लग्नचामरहस्तश्री शारदा परिवीजिता लज्जापदसमाराध्या लम्पटालकुलेश्वरी लब्धमाना लब्धरसा लब्धसम्पत्समुन्नतिः ह्रींकारिणी ह्रींकाराधिर्ह्रीं मध्या ह्रीं शिखामणिः ह्रींकारकुण्डाग्निशिखा ह्रींकारशशिचन्द्रिका ह्रींकारभास्कररुचिर्ह्रींकाराम्भोदचञ्चला ह्रींकारकन्दाङ्गुरिका ह्रींकारैकपरायणा ह्रींकारदीर्घिका हंसी ह्रींकारोद्यानकेकिनी ह्रींकारारण्यहरिणी ह्रींकारावालवल्लरी ह्रींकारपञ्जरशुकी ह्रींकाराङ्गणदीपिका ह्रींकारकन्दरासिंही ह्रींकाराम्भोजभृङ्गिका ह्रींकारसुमनोमाध्वी ह्रींकारतरुमञ्जरी सकाराख्या समरसा सकलागमसंस्तुता सर्ववेदान्ततात्पर्यभूमिः सदसदाश्रया सकला सच्चिदानन्दा। सद्गतिदायिनी। सनकादिमुनिर्ध्येया सदाशिवकुटुम्बिनी। सकलाधिष्ठानरूपा सत्यरूपा समाकृतिः। सर्वप्रपञ्चनिर्मात्री समानाधिकवर्जिता। सर्वोत्तुङ्गा सङ्गहीना सगुणा सकलेष्टदा। ककारिणी काव्यलोला कामेश्वरमनोहरा। कामेश्वरप्राणनाडी कामेशोत्सङ्गवासिनी। कामेश्वरालिङ्गिताङ्गी कामेश्वरसुखप्रदा। कामेश्वरप्रणयिनी कामेश्वरविलासिनी। कामेश्वरतपःसिद्धिः कामेश्वरमनःप्रिया। कामेश्वरप्राणनाथा कामेश्वरविमोहिनी। कामेश्वरब्रह्मविद्या कामेश्वरगृहेश्वरी। कामेश्वराह्लादकरी कामेश्वरमहेश्वरी। कामेश्वरी कामकोटिनिलया काङ्क्षितार्थदा। लकारिणी लब्धरूपा लब्धधीर्लब्धवाञ्छिता। लब्धपापमनोदूरा लब्धाहङ्कारदुर्गमा। लब्धशक्तिर्लब्धदेहा लब्धैश्वर्यसमुन्नतिः। लब्धबुद्धिर्लब्धलीला लब्धयौवनशालिनी। लब्धातिशयसर्वाङ्गसौन्दर्या लब्धविभ्रमा। लब्धरागा लब्धपतिर्लब्धनानागमस्थितिः। लब्धभोगा लब्धसुखा लब्धहर्षाभिपूरिता। ह्रीङ्कारमूर्तिर्ह्रीङ्कारसौधशृङ्गकपोतिका। ह्रीङ्कारदुग्धाब्धिसुधा ह्रीङ्कारकमलेन्दिरा। ह्रीङ्कारमणिदीपार्चिर्ह्रीङ्कारतरुशारिका। ह्रीङ्कारपेटकमणिर्ह्रीङ्कारदर्शबिम्बिका। ह्रीङ्कारकोशासिलता ह्रीङ्कारास्थाननर्तकी। ह्रीङ्कारशुक्तिकामुक्तमणिर्ह्रीङ्कारबोधिता। ह्रीङ्कारमयसौवर्णस्तम्भविद्रुमपुत्रिका। ह्रीङ्कारवेदोपनिषद् ह्रीङ्काराध्वरदक्षिणा। ह्रीङ्कारनन्दना रामनवकल्पकवल्लरी। ह्रीङ्कारहिमवद्गङ्गा ह्रीङ्कारार्णवकौस्तुभा। ह्रीङ्कारमन्त्रसर्वस्वं ह्रीङ्कारपरसौख्यदा। इति श्रीललितात्रिशतीस्तोत्रं सम्पूर्णम्।